માંડવી તાલુકાના સરસ્વતી વિદ્યા મંદિરમાં અભ્યાસ કરતા વિદ્યાર્થીએ ગીતાના શ્લોક બોલીને લોકોના મન જીત્યા। માંડવી તાલુકાના સરસ્વતી વિદ્યા મંદિરમાં અભ્યાસ કરતો ડાંગર અર્જુન જિગ્નેશભાઈ ઉંમર વર્ષ 8 ચોથા ધોરણમાં અત્યારે અભ્યાસ કરે છે। જેઓએ માતા પિતાનું નામ રોશન કર્યું, મુખ્ય ગીતાનો શ્લોક બોલીને લોકોના મન જીતી લીધા। તમામ શાળાઓના નાના બાળકોને પ્રેરણા મળે છે। ગીતાના શ્લોક ચોપડીમાં જોયા વગર મોઢે બોલે છે। આવા નાના છોકરા જો આવી રીતે ગીતાના શ્લોક બોલશે તો ભારત દેશની સંસ્કૃતિ ટકી રહેશે અને માતા પિતાનું નામ રોશન કરશે। રિપોર્ટ બાય રમેશભાઈ ભાનુશાલી, નલિયા, અબડાસા, કચ્છ। अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वां पर्युपासते एचाप्यक्षरमव्यक्तं तेषां क्रियगवित्तमा मय्यावेश्य मनो नित्ययुक्ता उपासते सद्दया परयोपेतास्ते मे युक्ततमा मता एत्वक्षरम् अनिर्देशं व्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थं चलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समभूतय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषां व्यक्तासक्तचेतसाम् अयक्ता गति दुःखं देहवद्भिर्वाप्यते एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येव योगेन मादयन्त उपासते तेषां समुद्धर्ता मृत्युसंसारसागरा भवामि न चिरात् पार्थ मय्यावेशितचेतसा मय्येव मनाद्वश मयि बुद्धिनिवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशय अथ चिन्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामेच्छाप्तुं धनञ्जय अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथ तदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् स यो हि ज्ञानमभ्यसनं ध्यानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागं त्यागात् शान्तिरनन्तरम् अद्रष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखशमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चय मय्यर्पिता मनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स मे प्रियः अनपेक्षः चुचिदक्ष उदासीनो गतव्यतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हस्यति न दृष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्ति मामे स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयो शीतोष्ण सुख दुःखेषु समसंग विवर्जित तुल्यनिन्दास्तु ते मौने सन्तुष्टो येन केनचित् अनिकेतः स्थिरमति भक्तिमान्य प्रियो नरः ये तु धर्माणि तमेदं व्यक्तं पर्युपासते श्रद्धाना मत्परमा भक्ता तेतीव मे प्रिय। जय मुरलीधर, जय द्वारकाधीश।